ॐ नमो वेङ्कटेशाय। श्री वेङ्कटेश्वर अष्टोत्तरशतनामावली। ॐ श्री वेङ्कटेशाय नमः। ॐ श्रीनिवासाय नमः। ॐ लक्ष्मीपतये नमः। ॐ अनामयाय नमः। ॐ अमृताशाय नमः। ॐ जगद्वन्द्याय नमः। ॐ गोविन्दाय नमः। ॐ शाश्वताय नमः। ॐ प्रभवे नमः। ॐ शेषाद्रिनिलयाय नमः। ॐ देवाय नमः। ॐ केशवाय नमः। ॐ मधुसूदनाय नमः। ॐ अमृताय नमः। ॐ माधवाय नमः। ॐ कृष्णाय नमः। ॐ श्रीहरये नमः। ॐ ज्ञानपञ्जराय नमः। ॐ श्रीवत्सवक्षसे नमः। ॐ सर्वेशाय नमः। ॐ गोपालाय नमः। ॐ पुरुषोत्तमाय नमः। ॐ गोपीश्वराय नमः। ॐ परस्मै ज्योतिषे नमः। ॐ वैकुण्ठपतये नमः। ॐ अव्ययाय नमः। ॐ सुधातनवे नमः। ॐ यादवेन्द्राय नमः। ॐ नित्ययौवनरूपवते नमः। ॐ चतुर्वेदात्मकाय नमः। ॐ विष्णवे नमः। ॐ अच्युताय नमः। ॐ पद्मिनीप्रियाय नमः। ॐ धरापतये नमः। ॐ सुरपतये नमः। ॐ निर्मलाय नमः। ॐ देवपूजिताय नमः। ॐ चतुर्भुजाय नमः। ॐ चक्रधराय नमः। ॐ त्रिधाम्ने नमः। ॐ त्रिगुणाश्रयाय नमः। ॐ निर्विकल्पाय नमः। ॐ निष्कळङ्काय नमः। ॐ निरान्तकाय नमः। ॐ निरञ्जनाय नमः। ॐ वीराभासाय नमः। ॐ नित्यतृप्ताय नमः। ॐ निर्गुणाय नमः। ॐ निरुपद्रवाय नमः। ॐ गदाधराय नमः। ॐ शार्घपाणे नमः। ॐ नन्दकिने नमः। ॐ शङ्खधारकाय नमः। ॐ अनेकमूर्तये नमः। ॐ अव्यक्ताय नमः। ॐ कटिहस्ताय नमः। ॐ वरप्रदाय नमः। ॐ अनेकात्मने नमः। ॐ दीनबन्धने नमः। ॐ आर्तलोकाभयप्रदाय नमः। ॐ आकाशराजवरदाय नमः। ॐ योगिहृत्पद्ममन्दिराय नमः। ॐ दामोदराय नमः। ॐ करुणाकराय नमः। ॐ जगत्पालाय पापाघ्नाय नमः। ॐ भक्तवत्सलाय नमः। ॐ त्रिविक्रमाय नमः। ॐ शिंशुमाराय नमः। ॐ जटामकुटशोभिताय नमः। ॐ शङ्खमध्योलसन्मुञ्जु नमः। ॐ किङ्किणाढ्यकरण्डकाय नमः। ॐ नीलमेघश्यामतनवे नमः। ॐ बिल्वपत्रार्चनप्रियाय नमः। ॐ जगद्व्यापिने नमः। ॐ जगत्कर्त्रे नमः। ॐ जगत्साक्षिणे नमः। ॐ जगत्पतये नमः। ॐ चिन्तितार्थप्रदायकाय नमः। ॐ जिष्णवे नमः। ॐ दशार्हाय नमः। ॐ दशरूपवते नमः। ॐ देवकीनन्दनाय नमः। ॐ शौर्ये नमः। ॐ हयग्रीवाय नमः। ॐ जनार्दनाय नमः। ॐ कन्याश्रवणतारेज्याय नमः। ॐ पीताम्बरधराय नमः। ॐ अनघाय नमः। ॐ वनमालिने नमः। ॐ पद्मनाभाय नमः। ॐ मृगयास्तमानसाय नमः। ॐ अश्वारूढाय नमः। ॐ खड्गधारिणे नमः। ॐ धनार्जनसमुत्सुकाय नमः। ॐ घनसारलसन्मध्य नमः। ॐ कस्तूरितिलकोज्ज्वलाय नमः। ॐ सच्चिदानन्दरूपाय नमः। ॐ जगन्मङ्गलदायकाय नमः। ॐ यज्ञरूपाय नमः। ॐ यज्ञभोक्त्रे नमः। ॐ चिन्मयाय नमः। ॐ परमेश्वराय नमः। ॐ परमार्थप्रदाय नमः। ॐ शान्ताय नमः। ॐ श्रीमते नमः। ॐ दोर्दण्डविक्रमाय नमः। ॐ परब्रह्मणे नमः। ॐ श्रीविभवे नमः। ॐ जगदीश्वराय नमः। इति श्री वेङ्कटेश्वर अष्टोत्तरशतनामावलिः సంపూర్ణం. నా వీడియో కనుక మీకు నచ్చినట్లయితే తప్పకుండా లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. నా ఛానల్ గ్రోత్కి సపోర్ట్ చేయండి. ఓం నమో వెంకటేశాయ అని కామెంట్ చేయండి. మరిన్ని స్తోత్రాలు, మంత్రాలు, పురాణాలు, కథల కోసం నా ఛానల్ని వీక్షించగలరు. ఓం నమో వెంకటేశాయ. ఏడుకొండలవాడ వెంకటరమణ గోవింద గోవింద.